श्रीशनि रक्षास्तवः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठ निभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं शनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः। श्रीशनिकवचम् चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं। शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरो मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरश्चेमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठ निभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं शनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः। चतुर्भुजं शनिं देवं चापतोणीकृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं। शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरो मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि
पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतम्। सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः। चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं। शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरो मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः। गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः। सर्वाणि च ममङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात्। इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु। शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतम्। सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः। चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं। शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः। कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः। भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ। पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा। कटिं मे विकटः पातु उरो मे घोररूपवान्। जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः।
गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः। चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरो मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः। चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु
उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जंगे मे मंगलप्रदः गुल्फो गुणाकरः पातु पादो मे पंगुपादकः सर्वाणि च ममंगानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेत् ग्रहगणोत्तमं सनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरु मे घोररूपवान् जानुनी पातु दीर्घो मे जंगे मे मंगलप्रदः गुल्फो गुणाकरः पातु पादो मे पंगुपादकः सर्वाणि च ममंगानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेत् ग्रहगणोत्तमं सनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ
पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरो मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरो मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन् मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत्
कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरो मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठ निभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नामा बलर्युतं सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः चतुर्भुजं शनिं देवं चापतोणी कृपाणकं वरदं भीमद्रष्टं च नीलाङ्गं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नकलङ्कृतं ज्वालोर्ध्वमुकुटाभासं नीलगर्धरथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गदसंस्थितं सर्वपीडाहारं नृणां ध्यायेद्ग्रहगणोत्तमं शनश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णो मे च शिखण्डिजः भुजो मे सुभुजः पातु हस्तो नीलोत्पलप्रभ पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु उरो मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्गे मे मङ्गलप्रदः गुल्फो गुणाकरः पातु पादो मे पङ्गुपादकः सर्वाणि च ममङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्री शनि कवचं श्री शनश्चरार्पणमस्तु। ओम श्री शनश्चराय नमः।